ऐं ओष्ठापिधानानकुलि क्लीं दन्तैः परिवृता पविः सौः सर्वस्यै वाच ईशाना चारुमामिह वादयेत् वद वद वाग्वादिनी स्वाहा ऐं ओष्ठापिधानानकुलि क्लीं दन्तैः परिवृता पविः सौः सर्वस्यै वाच ईशाना चारुमामिह वादयेत् वद वद वाग्वादिनी स्वाहा ऐं ओष्ठापिधानानकुलि क्लीं दन्तैः परिवृता पविः सौः सर्वस्यै वाच ईशाना चारुमामिह वादयेत् वद वद वाग्वादिनी स्वाहा ऐं ओष्ठापिधानानकुलि क्लीं दन्तैः परिवृता पविः सौः सर्वस्यै वाच ईशाना चारुमामिह वादयेत् वद वद वाग्वादिनी स्वाहा ऐं ओष्ठापिधानानकुलि क्लीं दन्तैः परिवृता पविः सौः सर्वस्यै वाच ईशाना चारुमामिह वादयेत् वद वद वाग्वादिनी स्वाहा ऐं ओष्ठापिधानानकुलि क्लीं दन्तैः परिवृता पविः सौः सर्वस्यै वाच ईशाना चारुमामिह वादयेत् वद वद वाग्वादिनी स्वाहा ऐं ओष्ठापिधानानकुलि क्लीं दन्तैः परिवृता पविः सौः सर्वस्यै वाच ईशाना चारुमामिह वादयेत् वद वद वाग्वादिनी स्वाहा ऐं ओष्ठापिधानानकुलि क्लीं दन्तैः परिवृता पविः सौः सर्वस्यै वाच ईशाना चारुमामिह वादयेत् वद वद वाग्वादिनी स्वाहा।